अस्य श्री सूर्यसहस्रनाम स्तोत्रस्य वेदव्यास ऋषिः अनुष्टुप् सविता देवता अभीष्टसिद्ध्यर्थे जपे विनियोगः। विश्वविद् विश्वजित्कर्ता विश्वात्मा विश्वतोमुख विश्वेश्वरो विश्वयोनिर् नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर् महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रियतः प्रियः नयः सहस्रवात्साधुर् दिव्यकुण्डलमण्डितः अव्यङ्गधारि धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः प्रपन्ने कल्पपातुत्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनाम्बरः अविचिन्त्य वपुश्रेष्ठो महायोगी महेश्वरः कान्तः कामानिरादित्यो नियतात्मा निराकुलः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पति अयुक्तो विश्वनिलयः संविभागे वृषध्वज वृषाकपिः कल्पकर्ता कल्पान्तकर्णो रविः एकचक्ररथो मौनी सुरतो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसु दिव्यकृद्दिमिकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेता परावरः परापरज्ञस्तरणि अंशुमाली मनोहरः प्राज्ञपतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतङ्गः पतगस्थाणुर् विहङ्गो विहगो वरः हर्यश्वो हरिताश्वश्च हरितश्वो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्मा विषगवरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्नि प्रपन्नः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिमिहिरो विविधाम्बरभूषणः खगप्रतर्दनो धन्यो अयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपति श्रीनिकेतनः श्रीकण्ठ श्रीधर श्रीमान् श्रीनिवासो वसुप्रदा कामचारी महामायो महोग्रो विदितामय तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सला कीर्ति कीर्तिकरो नित्यः कुण्डलीकवचीरथि हिरण्यरेतः सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो भोजिष्णुपाकशासनः समुद्रो धनदोधाता मान्धाता कश्मलापः तमोघ्नोध्वान्तः वह्निर्भूतान्तकरणो गुहा पशुमान् प्रियतानन्दो
सुरेश श्रीमताम्बर नित्योदितो नित्यरथ सुरेश सुरपूजित अजितो विजितो जेता जङ्गमस्तावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रद पर्जन्योऽग्निस्थितिस्थेय स्थविरोत्थनिरञ्जन प्रद्योतनोरथारूढ सर्वलोकप्रकाशक ध्रुवो मेषी महावीर्यो हंसः संसारतारक सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुताम्पति मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथ कृतकृत्यः सुलोचन विवस्वान् भानुमान् कार्य कारणस्तेजसान्निधि असङ्गामि तिग्मांशु धर्मांशुर्दीप्तिदीप्ति सहस्रदीप्तिर्भग्न सहस्रांशुर्दिवाकरः गभस्तिमान् दीप्तिमान् सत्त्वे मणिकुलद्युति भास्करः सुरकार्यज्ञ सर्वज्ञस्तीक्ष्णदीप्तिः सुरज्येष्ठ सुरपतिर्बहुज्ञो वचसाम्पति तेजो निधिर्बृहत्तेजा बृहत्कीर्ति बृहस्पतिः अहिमानूर्जितो धीमान्नामुक्तः कीर्तिवर्धन महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापि तापनो विश्वतापनः कार्तस्वरो ऋषिकेश पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहार स्थितिमान् केतुमान् नभः अनाद्यन्तोऽच्युतो विश्वो विश्वामित्रो वृणिर्विराट् अमुक्तकवचो वाग्मी कञ्चुकी विश्वभावन अनिमित्तगतिः श्रेष्ठ शरण्यः सर्वतोमुख मृगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायु सिद्धकार्यो जनेश्वरः प्रभो विगाहनः सत्य सवितात्मा मनोहर हारी हरिर्हरो वायुर् कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणं महेन्द्रो विष्णुतः स्तोत्रं स्तुतिहेतु प्रभाकरः सहस्रकर आयुष्मान् रोगदः सुखदः सुखी व्याधिहा सुखदः सौख्यं कल्याणं कलताम्बरः आरोग्यकारणं सिद्धिर्वृद्धिर्वृद्धि बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् रत्नो बुधो महान् प्राणवान् धृतिमान् धर्मो धर्मकर्ता ऋषिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योतः सहस्रकिरणकृति केयूरीभूषणोद्भासि भासितो भासनो नलः शरण्यार्तिहरो होता अद्योतः खगसत्तमा सर्वद्योतो भवोद्योतः सर्वद्युतिकरो मतः कल्याण कल्याणकर कल्यः कल्यकरः कवि कल्याण कृत्कल्यवपु सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीशस्त्रैलोकेषु वशानुगः तेजस्वी सुयशाश्वर्ष्मि वर्णाध्यक्षो बलिप्रियः यशस्वी तेजोनिलयः तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति आशुगो गतिमान् खगः गोपतिर्ग्रहदेवेषु गोमानेकः प्रभञ्जनः जनिता प्रजनो
काशी योगनित्यो नवस्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमति कृताभिख्यविशेषकः शिष्टाचार शुभाचार स्वचाराचार तत्परः मन्दारो माठरो वेणु क्षुधापक्ष्मापतिर्गुरु सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभन महाश्वेतप्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववीरप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारग क्रियावानसितो जिष्णुर्वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूषो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधर सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहो प्रकृतिर्विकृतिर्गुणः अन्धकारः श्रेष्ठो युगावर्तो युगावित् अप्रमेयः सदा योगी निरहङ्कार ईश्वर शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमान्मुच्चै नकारो वृत्तिदो नलः बलदो बन्धुर्मतिमान् बलिनाम्बरः अनङ्गो नागराजेन्द्र पद्मयो निर्गणेश्वर